ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभ्रविजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्तप्रकरणं पठन्तः स्मः। तिङन्तप्रकरणे अपि अत्र अवान्तरप्रकरणं णिच्प्रकरणम् अस्माकं गते पाठे सम्पन्नतां गतम्। तत्र णिच्प्रकरणस्य अन्तिमः पाठः 17 पाठः गतपाठः अस्मत्क्रमे सम्पन्नः। अत्र ईर्ष्य इति धातोः विषये सर्वादौ अस्माभिः विशेषः दृष्टः। ईर्ष्यते तृतीयस्येति वक्तव्यम् इति। तत्र वार्तिकस्य द्विधा अर्थः दृष्टः। तृतीयव्यञ्जनस्य तृतीयैकाचः वा अर्थः इति। तर्हि तृतीयव्यञ्जनस्य द्वित्वपक्षे तु ऐर्ष्यियत् इति रूपं साधितम्। तृतीयैकाचत्र न सम्भवति, तत्तु सन्नन्ते एव सम्भवति। अतः प्रकृते द्वितीयस्य एव एकाचः द्वित्वे सति पक्षे ऐर्षिष्यत् इति च रूपं भवति इति अस्माभिः पठितम्। व्याख्यायां कृता चर्चा अपि दृष्टा। ततः ग्रन्थस्य अन्ते प्रकरणस्य अन्ते प्रार्थयन्ति शयनोत्थितं प्रियाः इति माघस्य अण्यन्तार्थापन्नः प्रार्थयन्तीति प्रयोगः युक्त्या साधितः। तत्र निवृत्तप्रेषणाद्धातोः हेतुमण्णौ शुद्धेन तुल्योऽर्थः इत्युक्तम्। अतः शुद्धेन तुल्यः अर्थः नाम तत्र हेतुमण् भवति, परन्तु णिजर्थः तत्र न भवति। शुद्धधातोः यः अर्थः भवति स एव तत्र अर्थः भवति। हेतुमण्यन्तात् तु णिचश्च इत्यस्य उपस्थित्या उभयपदित्वं भवति। स्वार्थण्यन्तः यः अर्थधातुः ततः तु आगर्वीयत्वात् आत्मनेपदत्वम् एव भवति, आत्मनेपदप्रत्ययः एव भवति इति तत्तु पूर्वं पठितम्। तत्र भाष्ये इदं भवति इत्यपि तत्र उक्तं। निवृत्तप्रेषणाद्धातोः प्राकृते अर्थे णिजिष्यते इति। णेरणौ यत्कर्मणो चेत् स कर्ता नाध्यान इति भाष्ये इदं भवति इति च व्याख्यात्र उक्तम्। एवञ्च अयं 17 पाठः गतपाठः प्रवृत्तः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। निवृत्तं प्रेषणं यस्मात् स निवृत्तप्रेषणः सम्प्रति अविवक्षितप्रेषणमित्यर्थः। तस्मात् धातोः भूतपूर्वगत्या प्रेषणमादाय हेतुमण्णौ कृतेन शुद्धे णिजविहीनेन धातुना तुल्योऽर्थः प्रतीयते इत्यर्थः। तदुक्तं निवृत्तप्रेषणात् धातोः प्राकृते अर्थे णिजिष्यते इति। इदं च णेरणौ इति सूत्रे भाष्ये स्पष्टम्। एतावान् विशेषः गते पाठे प्रवृत्तः। गतः पाठः 17 पाठः णिच्प्रकरणस्य अन्तिमः पाठः अभूत्। प्रकरणञ्च सम्पन्नतां गतम्। मित्राणि, अधुना वयम् अग्रिमस्य प्रकरणस्य आरम्भं कुर्वन्तः स्मः। अग्रिमप्रकरणं सन्-प्रकरणं भवति। सन् इति कश्चन प्रसिद्धः प्रत्ययः पठिष्यते अस्माभिः। पूर्वमपि पठितः वर्तते। मान् वददांशान्भ्यो दीर्घश्चाभ्यासस्य। तत्र प्रकृते तु सनः कश्चन विशिष्टः अर्थः पठिष्यते। सन्नन्तप्रक्रियायाः अथवा सन्प्रकरणस्य अस्य अस्माकं क्रमे एषः प्रथमः पाठः अधुना तत्र आरब्धो भवति। तत्र व्याख्याता कथयति अथ सन्प्रक्रियाः निरूप्यन्ते इति।
सैद्धान्तिकाः बहवः विशेषाः अत्र पठनीयाः वर्तन्ते प्रक्रियासहिताः। तत्र भवन्तः सामान्येन संस्कृतव्यवहारे सन्नन्तपदानि सन्नन्तक्रियापदानि श्रुतवन्तः स्युरेव। यथा बालः पाठं पठति, अत्र पठति इति क्रियायाः सन्नन्तक्रियात्वेन यदि अहं वाक्यं वदामि तर्हि बालकः पाठं पिपठिष्यति, बालकः पाठं पिपठिष्यति इति सन्नन्तक्रियापदं भवति। कोऽर्थः? पठितुम् इच्छति इत्यर्थः। एवमेव गच्छति जिगमिषति नाम गन्तुम् इच्छति, लिखति लिलेखिषति लिलिखिषति इति वा नाम लेखितुम् इच्छति, पश्यति दिदृक्षति दिदृक्षते द्रष्टुम् इच्छति इति एवं रीत्या सन्नन्तक्रियापदानां स्वरूपं भवति। तत्र के विशेषाः? कथमत्र प्रक्रिया भवति? किमत्र व्याकरणं? किमत्र शब्दानुशासनं? तद् अस्माभिः अधुना अग्रे पठनीयं वर्तते। समीचीनं। ततः इदानीम् अस्माभिः सूत्रं प्रथमं पठनीयं वर्तते, सन्प्रत्ययविधायकम्। तत्र कथयति, व्याख्याता इङ्गितं करोति, धातोः कर्मणः मूलं पश्यामश्चेत् धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रं भवति। तत्र धातोः नाम पदपरिचयः अस्माभिः प्राप्तव्यः वर्तते। सूत्रे धातोः इति पञ्चमी विभक्तेः एकवचनं भवति, कर्मणः इत्यपि पञ्चमी विभक्तेः एकवचनं भवति, समानकर्तृकात् इत्यपि पञ्चमी एकवचनमेव भवति, इच्छायाम् इति सप्तमी विभक्तेः एकवचनमस्ति, वा इति अव्ययपदं भवति। धातोः कर्मणः समानकर्तृकात् इच्छायां वा पञ्चपदानि सूत्रे वर्तन्ते। तत्र समानकर्तृकात् अत्र विग्रहः कथमिति चेत्, समानः कर्ता यस्य सः समानकर्तृकः, तस्मात् समानकर्तृकात् इति। कस्येदं विशेषणम् इति अचिरेण एव विषयः स्पष्टः भविष्यति। धातोः एव विशेषणं वस्तुतः, धातोः कर्मणः समानकर्तृकात् इति, समानकर्तृकात् धातोः, परन्तु समानकर्तृकत्वं नाम समानः कर्ता यस्य, अत्र कयोः द्वयोः क्रिययोः समानः कर्ता उच्यमानः वर्तते, तद् अचिरेण विषयः स्फुटतां यास्यति। व्याख्याता कथयति, गुप्तिजिगिद्भ्यः सन् इत्यतः सन् इत्यनुवर्तते। भवन्तः अष्टाध्याय्याः क्रमं तु जानन्ति एव, तृतीयाध्यायस्य प्रथमे पादे एव अयं विषयः। गुप्तिजिगिद्भ्यः सन्मान् वददांशान् दीर्घश्चाभ्यासस्य इत्यादीनि सूत्राणि वर्तन्ते, तत्रैव तस्मिन्नेव क्रमे तस्यैव पादस्य सप्तमम् इदं सूत्रं भवति। कथयति, इच्छायां श्रुतत्वात् तां प्रति एव कर्मत्वं विवक्षितम्। एवं खलु, प्रकृते इच्छा श्रूयमाणा वर्तते खलु, इच्छायां वा, अतः तां प्रति एव कर्मत्वम् अत्र विवक्षितं वर्तते। इदानीं कस्येदं कर्म भवेत् तदपि अचिरेण स्फुटं भविष्यति। कथयति, तथा
कर्तृकत्वमपि इच्छानिरूपितमेव विवक्षितम्। इच्छया एव समानकर्तृकमपि निरूप्यते। अयं विषयः इतोपि स्फुटताम् अचिरेण यास्यति। अग्रे कथयति, कर्मेति स्ववाचकशब्दद्वारा धातौ सामानाधिकरण्येन अन्वेति। नाम कर्मणः इत्यपि धातोः एव विशेषणं। सूत्रे कर्मणः इति समानकर्तृकादिच्छात् इति च इति धातोः एव विशेषणम्। अतः उक्तं कर्म इति स्ववाचकशब्दद्वारा धातौ सामानाधिकरण्येन अन्वेति। नाम कर्म इति पदं कर्मन् इति भवति वस्तु, मूलशब्दः कर्मन्, निष्पन्नं पदं कर्म इति। स्ववाचकशब्दद्वारा स्वस्य वाचकत्वेन यः शब्दः प्रयुज्यते तद्वारा, इदमपि रहस्यम् इदानीम् अचिरेण सूत्रार्थस्य अवगमनसमये स्फुटीभविष्यति। एतावत् अन्वयं कथयन्नस्ति। कथयति, एवञ्च इच्छासमानकर्तृकत्वे सति इच्छाकर्मीभूतः यः व्यापारः तद्वाचकात् धातोः इच्छायां सन् स्यात् इति फलति। एवं खलु, इच्छासमानकर्तृकत्वे सति इच्छाकर्मीभूतः यः व्यापारः, व्यापारः नाम क्रिया, स च कस्य अर्थः, धातोः अर्थः, कः, व्यापारः। नाम तादृशः व्यापारः, तादृशी क्रिया, तादृशः व्यापारः यस्य इच्छासमानकर्तृकत्वं भवति, इच्छाकर्मीभूतः यः व्यापारः, नाम इच्छाकर्मीभूतः अपि सः व्यापारः भवेत्, इच्छायाः कर्मभूतः अपि सः व्यापारः भवेत्। तद्वाचकात् धातोः, नाम तादृशवाचकात् धातोः सन् वा स्यात् इति फलति। तदाह इशिकर्मण इत्यादि मूलसूत्रार्थः द्रष्टव्यः। इशिकर्मणः इषिणैककर्तृकात् धातोः सन् प्रत्ययः वा स्यात् इच्छायाम्। एवं खलु, नाम इच्छार्थकः यः धातुः, इषु इच्छायाम् इति धातुः पठितः खलु अस्माभिः। इच्छार्थकः यः धातुः तस्य धातोः कर्म भवति, अपि च ईषधातुना सह समानकर्तृकत्वमपि भवति यस्य धातोः। तत्र व्यापारः इति व्याख्यात्रा सरलतया उक्तं, यतोहि व्यापारः नाम धातोः एव अर्थः खलु। यस्य धातोः, एवं खलु, तादृशधातोः इच्छार्थे एव विकल्पेन सन्प्रत्ययः भवति इति भावः। तर्हि इच्छायां तत्र धातोः कर्मणः समानकर्तृकादि इच्छायां वा, इच्छायाम् इति दलनिवेशनेन एव एतावान् अर्थः प्रकृते लभ्यते। एवं खलु। इदानीम् अस्य उदाहरणे समन्वयनं कर्तव्यम्। व्याख्याता किं कथयति आदौ तत् पश्यामः। इषिरिच्छा, इषिः नाम इच्छा, इषिणा एककर्तृत्वात् इषिकर्मीभूतव्यापारवाचकात् धातोः इत्यर्थः। एवं खलु। अग्रे कश्चन विशिष्टः विचारः करिष्यते, परन्तु ततः पूर्वम् एकस्मिन् उदाहरणे समन्वयनं कुर्मः। तेन विषयः इतोपि स्फुटतां गमिष्यति। एतावता तु आम्, एवं सूत्रमस्ति, एवं विग्रहः अस्ति, एवमत्र अस्य अनुवर्तनमस्ति, एवमत्र सूत्रार्थः भवति, परन्तु सूत्रार्थस्य उदाहरणे यदि तत्र अस्माभिः सङ्गतिः कृता तदा विषयः इतोपि स्फुटतां याति। मूले एव उदाहरणं दत्तमस्ति, पठितुम् इच्छति पठिष्यति। एवं खलु। तर्हि पठितुम् इच्छति इति विग्रहः दृश्यते सन्नन्तस्य। धातुः कः अत्र? पठधातुः।
एवं खलु। पठितुम् इति तुमुन् प्रत्ययः वर्तते खलु, तत्र धातुः कः, पठ, एवं खलु। तस्य कः अर्थः, पठनम्, एवं खलु। नाम व्यापारः तत्र पठनम् अस्ति। तत् कस्य कर्म, इच्छति, नाम इषिकर्म वर्तते तत्, नाम इषिकर्मणः इच्छति इति क्रियायाः कर्म भवति पठनं। इषिणैककर्तृकात् धातोः, अपि च इषिणा एककर्तृत्वमपि अस्ति अस्य पठधातोः। नाम तत्र इच्छति इत्यस्य यः कर्ता, नाम इच्छायाः यः कर्ता, स एव कर्ता पठनस्यापि अस्ति, अतः एककर्तृत्वम् अस्ति वा न वा। इच्छायाः अपि कर्ता कश्चन एकः एव भवति। अत्र देवदत्तादिः कश्चन अध्याहार्यः। इच्छायाः कर्ता अपि देवदत्तः अस्ति, पठनस्य कर्ता अपि देवदत्तः अस्ति, अतः इषिणा एककर्तृत्वमपि वर्तते। कस्य, पठधातोः। तादृशात् धातोः सन्प्रत्ययः भवति इति भावः। इति इतोपि सरलतया अवगन्तुं शक्नुमः। व्याख्यायां बहु किमपि उक्तं चेत् साक्षात् सूत्रार्थं गृहीत्वा पठितुम् इच्छति इत्यत्र, देवदत्तः पठितुम् इच्छति इत्यत्र समन्वयः कर्तव्यः। एवं खलु। इदानीम् अग्रे केचन विशेषाः उच्यमानाः वर्तन्ते, सैद्धान्तिकाः विशेषाः। एतावता अस्माभिः सूत्रार्थः विचारितः वर्तते। इदानीम् अग्रे विचारः प्रवर्तते, सनः आर्धधातुकत्वं वा सार्वधातुकत्वं वा। तिंशित् सार्वधातुकम् इति खलु अस्माभिः पठितम्। आर्धधातुकं शेषः, एवं खलु। कथयति, ननु समानकर्तृकाद् इत्युक्त्या एव धातोः इति लब्धम्। समानकर्तृकाद् इति पदनिवेशे सत्येव धातोः इति लब्धं। धातोः इति सूत्रे कुतः गृह्यते, कर्मणः समानकर्तृकादिच्छायां वा। नाम समानकर्त्रोः यदा विषयः भविष्यति, एवं किल, तदा निश्चयेन तत्र कश्चन धातुः उपस्थितः भवत्येव खलु। यदि समानकर्ता कयोः, कर्त्रा किं क्रियते, क्रिया क्रियते, एवं खलु। तर्हि समानकर्तृकत्वं नाम समानकर्ता यस्य, समानः कर्ता यस्य, एवं खलु। नाम यस्य कस्य, व्यापारस्य, व्यापारः नाम क्रिया। तर्हि व्यापारे व्यापारचर्चायां जातायां व्यापारमूलकः धातुः तु लभ्यते एव खलु। समानकर्तृकात् इत्यनेनैव धातोः लभ्यते खलु। तर्हि धातोः इति पदं सूत्रे कुतः कथयति, तदेव नाम कथं लभ्यते इति तद् व्याख्याता अपि कथयन्नस्ति। धात्वर्थव्यापाराश्रयस्यैव कर्तृत्वादित्यत आह धातोः इति कथयति। मूले उक्तं धातोः विहितत्वात् सनः आर्धधातुकत्वम् इति कथयति। धातोः इति विहितस्य एव प्रत्ययस्य आर्धधातुकत्वं। नाम धातोः विहितस्य एव प्रत्ययस्य, प्रत्ययः नाम अत्र कः प्रत्ययः, कस्य प्रत्ययस्य सन्दर्भः वर्तते, सन् इत्येतस्य। धातोः विहितस्य एव सन् प्रत्ययस्य आर्धधातुकत्वम् इति भावः। अग्रे कथयति, ननु धातोः परः, अत्र किञ्चित् पाठः नष्टः अस्ति। अत्र ननु इति नास्ति, नतु इति तु स्पष्टमेव अस्ति। धातोः परस्य इति कर्तव्यम्। एवं खलु। किं पश्यन्तु, धातोः विहितस्य एव प्रत्ययस्य आर्धधातुकत्वम्, एवं खलु। न तु धातोः परस्य, एवं खलु। अत्र ईषद् व्याख्याभेदः अस्ति, परन्तु लक्ष्यं नाम लक्ष्यं किम् अस्ति, किं प्रयोजनमस्ति, किमत्र साधयितुम् इष्यते इति तु
अचिरेण अस्य सिद्धान्तस्य स्फुटता भविष्यति। कथयति अन्यथा जुगुप्सते इत्यत्र धातोः इति अविहितस्यापि गुप्तिकिद्भ्यः सन् इति आर्धधातुकत्वापत्तौ लघुपदगुणापत्तेरिति भावः। जुगुप्सते इति खलु साध्यते, जुगोप्स्यते इति रूपं स्यात्। तत्र धातोः इति नास्ति, यद्यपि गुप् तिज् किद् इत्यादयः अपि धातवः एव सन्ति, परन्तु धातोः इति शब्दमुच्चार्य तत्र सन्न विहितः वर्तते। अतः धातोः विहितस्य एव सनः आर्धधातुकत्वं भवति। यत्र धातोः इति उच्चार्य सन्विहितः वर्तते तत्र आर्धधातुकत्वं न भवति। एवं खलु। अतः प्रकृते धातोः इति साक्षात् पदमुच्चार्य एव सन् विधीयमानः वर्तते प्रकृतसूत्रे, अतः सनः अत्रैव आर्धधातुकत्वं वर्तते। गुप्तिचिकिद्भ्यः सन् इत्यादिषु यः सन् विहितः वर्तते सः आर्धधातुकत्वं न भवति इति प्रकृतसूत्रे धातोः इति ग्रहणात् ज्ञायते। अन्यथा स्मानकर्तृकात् इत्यनेनैव धातोः अर्थलाभे जाते, पुनः धातोः इति पदस्य ग्रहणस्य का अपेक्षा? व्यर्थं खलु। व्यर्थं तु कार्यं सूत्रकारः न करोति। अत्र किमपि तेन वक्तुम् इष्यमाणं वर्तते, किं वक्तुं ज्ञाप्यते तेन, इदमेव तत्र ज्ञाप्यते। किं धातोः विहितः यः सन् तस्य आर्धधातुकत्वं, धातोः इति पदम् अनुच्चार्य गुप्तिचिकिद्भ्यः सन् इत्यादिषु यः विहितः सन् तस्य आर्धधातुकत्वं न, तत्रापि धातवः एव सन्ति इति अङ्गीकुर्मः, परन्तु धातोः गुप्तिचिकिद्भ्यः सन् इति नोक्तम्। फलं तु आर्धधातुकत्वाभावे लघुपदगुणाभावः, तदर्थम् आर्धधातुकपरकत्वम् अपेक्षितं भवति। अन्यथा जुगोप्सते इति अनिष्टं रूपं भवति स्म भोः इति भावः। एवं खलु। तर्हि अस्तु, तत्र आर्धधातुकत्वं नास्ति, प्रकृतेपि आर्धधातुकत्वसम्पादने किं प्रयोजनं? कथयति अस्य सनः आर्धधातुके फलमाह इडिति मूले उक्तं खलु। धातोः विहितत्वात् इह सनः आर्धधातुकम् इट् इति न इडागमः भवति। इदानीं पठधातोः सन् प्रत्ययः कृतः, एवं खलु। सनि च परतः आर्धधातुकस्य इडवलादेः इत्यनेन इडागमः भवति इति। अतः तत्र पठ इ सा इति स्थितिः जायते वा न वा? अग्रे कथयति द्वित्वमिति संज्ञोः इत्यनेन इति भावः। वयं तर्हि पठ इ स इत्यवस्थायां स्मः खलु। संज्ञोः इति च सूत्रम् अस्माभिः तत्र जुगुप्सते इति रूपस्य उदाहरणसाधनवेलायां पूर्वं पठितं। तत्र तर्हि का अवस्था का जाता अस्ति अस्माकं सविधे? पठ पठ इ स इति स्थितिः। कथयति अभ्यासस्य इत्त्वविधिं, व्याख्याता कथयति अभ्यासस्य इत्त्वविधिं स्मारयति। सनिपरतः इत्त्वं द्वित्वं खलु जातं, तत्र इडागमः सनः विहितः वर्तते। अतः इट् सहितः सन् सन्नेव तस्यैव अवयवत्वेन इट् आगत्य स्थितः, अतः इटा व्यवधानमस्ति इति न शङ्कनीयम्। अस्तु, तर्हि पठ पठ इ स, तद् अभ्यासस्य इत्त्वविधिः पूर्वं पठितः वर्तते खलु, संज्ञतः इति खलु। नाम द्वित्वानन्तरमत्र अन्यदपि कार्यं भवति खलु। तत्र हलादिशेषः, पूर्वोऽभ्यासः हलादिशेषः। प पठ इ स, पठि स इति जातं। संज्ञतः इत्यनेन अभ्यास इत्त्वे सति पिपठि स षत्वं भवति पिपठिषा। पिपठिषा इति सन्नन्तः
अत्र धातुः सिद्धः भवति। स्नाद्यन्ताधातवः इत्यनेन धातुसंज्ञा भवति। अधुना अस्मात् तत्र सुप् क्षन्तव्यं तिप् इति प्रत्ययः भवति। तिपि सति लट् भवति। तत्र तिपः क्षन्तव्यः लट् लकारः भवति, लटः तिप् भवति, तिपः सार्वधातुकसंज्ञा भवति, अतः कर्तृशप्, कर्तृर्थे सार्वधातुके परतः शप् इति विकरणप्रत्ययः भवति। पिपठिष अति इति भवति। पिपठिष अति इत्यवस्थायां तत्र पर अतो गुणे इत्यनेन पररूपे सति पिपठिषति इति रूपं सिद्धं भवति। तत्र व्याख्याता कथयति पठितुमिच्छति भावस्तुमुनर्थः। तुमुनः अर्थः प्रकृते भावः वर्तते। एवं खलु, नाम भावः नाम सिद्धावस्थापन्नः धात्वर्थः भावः, धातोः अर्थः भावः इति। एवं खलु, कथयति अव्ययकृतो भावे इति। अव्ययकृतः भावे अर्थे भवन्ति इत्युक्तेः, नाम इति उक्तिः वर्तते। अग्रे तद् कदाचित् कृत्सु पठ्येत। कथयति धात्वर्थः एव भावः इत्युच्यते। तदेव इदानीमेव मया उक्तं खलु। भावः नाम कः? धात्वर्थः भावः भवति। एवं खलु। तथा च पठितुम् इत्यस्य पठनक्रिया एव अर्थः, तां पठनक्रियाम् इच्छति इति भावः। तस्मिन् पठने इच्छाकर्मकत्वम् इच्छासमानकर्तृकत्वं च सनागम्यते वा न वा? तथा च स्वकर्तृकं पठनम् इच्छति इत्यर्थे पिपठिषति इति शब्दः वर्तते इत्युक्तं भवति इति भावः। समीचीनम्। अग्रे कानिचन प्रत्युदाहरणानि सन्ति, तेषां विषये अपि चर्चा अस्माभिः करिष्यते। परन्तु ततः पूर्वम् इदानीं सन्नन्तस्य अपि धातूनां वयं यं धातुं वयम् अत्र सन्नन्तत्वेन साधयिष्यामः अस्मिन् प्रकरणे, तत्तद्धातोः अपि सर्वस्मिन् लकारे रूपाणि वयं वक्ष्यामः। एवं खलु। अपि च प्रकृते सन्नन्तात् आत्मनेपदं वा परस्मैपदं वा इति जिज्ञासायां तत्र पूर्ववत्सनः इति भवति खलु। पूर्ववत्सनः किमुच्यते? तत्सूत्रं यद्यपि अग्रे पठिष्यते। सनः पूर्वः यः धातुः आत्मनेपदी तद्वत् सन्नन्तात् आत्मनेपदत्वम् आत्मनेपदं भवति। एवं खलु। नाम कौमुद्यां तु इदं सूत्रमग्रे आगमिष्यति, अस्माभिः पठनीयं वर्तते। सनः पूर्वः यः धातुः तेन तुल्यं सन्नन्तात् अपि आत्मनेपदं भवति। एदि धिषते इत्यादीनि उदाहरणानि अग्रे पठिष्यन्ते। सद्यः तु प्रकृते पठधातुः परस्मैपदी इति कृत्वा ततः प्रकृते परस्मैपदसंज्ञकः प्रत्ययः एव सन्नन्तादपि कर्तव्यः इति सद्यः भवतु। कश्चन विशेषः यदि आयास्यति तदा द्रक्ष्यामः। ततः एवमेव यदि सन् यस्मात् धातोः विहितः वर्तते सः धातुः यदि उभयपदी तर्हि सन्नन्तप्रयोगाः अपि उभयपदिनः भविष्यन्ति। आत्मनेपदात् यदि विहितः तर्हि आत्मनेपदिनः भविष्यन्ति। परस्मैपदात् प्रकृते यथा वर्तते एव तथा चेत् परस्मैपदिनः एव भविष्यन्ति इति भावः। तर्हि प्रकृते अपि सर्वस्मिन् लकारे अस्माभिः रूपाणि वक्तव्यानि। तत्र लटिपरस्मैपदपक्षे पिपठिषति पिपठिषतः पिपठिषन्ति पिपठिषसि पिपठिषथः पिपठिषथ पिपठिषामि पिपठिषावः पिपठिषामः। एवं खलु। लिटि पिपठिष इति अनेकाच् वर्तते धातुः।
अतः कास्यनेकाजां वक्तव्यः लिटि इत्यनेन आमः अनुप्रयोगः भवति क्षन्तव्यम् आम् प्रत्ययः भवति आम् प्रत्ययः भवति चेत् गृभस्थीनाम् अनुप्रयोगः भवति अतः गृभस्थीनाम् अनुप्रयोगे सति रूपत्रैविध्यम् अत्र पूर्ववत् भविष्यति नाम एतावता अस्माभिः अण्यन्तादिषु यत्र यत्र पठितं तथा अतः क्रियः अनुप्रयोगे पिपठिष इति धातुः खलु अतः पिपठिषान् चकार पिपठिषान् चक्रतुः पिपठिषान् चक्रुः पिपठिषान् चकर्थ पिपठिषान् चक्रतुः पिपठिषान् चक्र पिपठिषान् चकार पिपठिषान् चकर पिपठिषान् चक्रुव पिपठिषान् चक्रुम भुविलिटि तत्र पिपठिषां बभूव पिपठिषां बभूवतुः पिपठिषां बभूवुः पिपठिषां बभूविथ पिपठिषां बभूवथुः पिपठिषां बभूव पिपठिषां बभूव पिपठिषां बभूविव पिपठिषां बभूविम असिलिटि पिपठिषामास पिपठिषामासतुः पिपठिषामासुः पिपठिषामासिथ पिपठिषामासथुः पिपठिषामास पिपठिषामास पिपठिषामासिव पिपठिषामासिम एवं खलु तत्र लुटि पिपठिष इत्यतः तद् लुटः परस्मै डारौ रस इत्यादिकं सर्वं पुरस्कृत्य पिपठिष ता नाम अत्र अतो लोपः इत्यनेन सकारोत्तरवर्तिनः अकारस्य लोपः अपि भविष्यति आर्धातुकसेड्वलादित्यनेन इडागमादिकं सर्वं कृत्वा रूपाणि भविष्यन्ति पिपठिषिता पिपठिषितारौ पिपठिषितारः पिपठिषितासि पिपठिषितास्थः पिपठिषितास्थ पिपठिषितास्मि पिपठिषितास्वः पिपठिषितास्मः समीचीनं लृट् लकारे पिपठिषिष्यति अत्रापि इडागमः पिपठिषिष्यति पिपठिषिष्यतः पिपठिषिष्यन्ति पिपठिषिष्यसि पिपठिषिष्यथः पिपठिषिष्यथ पिपठिषिष्यामि पिपठिषिष्यावः पिपठिषिष्यामः लोटि पिपठिषतु तद् पिपठिष इति धातुः सर्वत्र ग्राह्यः पिपठिषतु पिपठिषतात् पिपठिषतु पिपठिषतात् पिपठिषतां पिपठिषन्तु पिपठिष पिपठिषतात् पिपठिषतं पिपठिषत पिपठिषाणि पिपठिषाव पिपठिषाम एवं खलु लङि अपि पठिषत् किं भविष्यति अपि पठिषत् अपि पठिषताम् अपि पठिषन् अपि पठिषः अपि पठिषतम् अपि पठिषत अपि पठिषम् अपि पठिषाव अपि पठिषाम इति लङि इति पिपठिषेत् पिपठिषेतां पिपठिषेयुः पिपठिषेः पिपठिषेतं पिपठिषेत पिपठिषेयं पिपठिषेव पिपठिषेम एवं खलु ततः आशीर्लिङ्गकारः पिपठिष्यात् पिपठिष्यास्तां पिपठिष्यासुः पिपठिष्याः पिपठिष्यास्तं पिपठिष्यास्त पिपठिष्यासं पिपठिष्यास्व पिपठिष्यास्म लुङि अपि पठिषीत् अपि पठिषिष्टाम् अपि पठिषुः नैव अपि पठिषिषुः अपि पठिषीः अपि पठिषिष्टम् अपि पठिषिष्ट अपि पठिषिषम् अपि पठिषिषाव अपि पठिषिषाम एवं खलु लृङि परस्मैपदपक्षे न क्षन्तव्ये लिङि पिपठिष्यति इति आसीत् खलु पूर्वं पिपठिष्यति तर्हि लृङि अपि पठिषिष्यत् अपि पठिषिष्यताम् अपि पठिषिष्यन् अपि पठिषिष्यः अपि पठिषिष्यतम् अपि पठिषिष्यत अपि पठिषिष्यम् अपि पठिषिष्याव अपि पठिषिष्याम इति इमानि अत्र रूपाणि भवन्ति अधुना अग्रे दलकृत्यं किञ्चन उच्यमानं वर्तते तत्र कथयति
कर्मणः किं धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यत्र कर्मणः इति कुतः उच्यते? यस्मात् अयमर्थः लब्धः इषिकर्मणः तत्र कथयति गमनेन गच्छति इति करणां मा भूत् इति। गमनेन इच्छति अत्र गमनं करणं वर्तते। एवं खलु? अतः कृत्वा प्रकृते यद्यपि गमनं यत् करणं वर्तते तस्मिन् करणे अपि कर्ता यः वर्तते सः एव इषि नाम इच्छाक्रियायामपि सः एव कर्ता भवति। तथापि प्रकृते गमनं यदस्ति तत् करणं वर्तते, साधकतमं करणं। करणं वर्तते इति कारणात् प्रकृते गम् धातोः सन्न भवति, अन्यथा जिगमिषति इति रूपं गमनेन इच्छति इत्येतस्मिन् अर्थे जिगमिषति इति रूपं भवति स्म। इति उच्यते, इति अत्र विशेषः अस्ति। अग्रे उच्यते समानकर्तृकात् किं समानकर्तृकत्वमपि अपेक्षितं न इषिकर्मणः इषिणैककर्तृकात् धातोः सन् प्रत्ययः इत्युक्तं खलु। वा न वा? इषि धातुः यः वर्तते अथवा इच्छा या क्रिया वर्तते तस्याः कर्म अपि च इषिणा नाम इषिणैक नाम तत्र यस्मात् धातोः इच्छार्थे प्रत्ययः विधेयः वर्तते तद्धातुगतः यः व्यापारः तस्यापि कर्ता एकः एव भवेत् इति खलु अस्माभिः पूर्वं पठितं। तर्हि तत् कुतः उच्यते? तद् यदि नोच्येत कापत्तिः तदुच्यते। किं समानकर्तृकात् इति किं शिष्याः पठन्तु इति इच्छति गुरुः। प्रकृते पठनक्रियायाः कर्तारः के इति चेत् शिष्याः। एषणक्रियायाः कर्ता कः इति चेत् गुरुः। अतः प्रकृते शिष्याः पिपठिषन्ति गुरुः इति वाक्यं यदि कुर्मः अर्थः एव न लभ्यते। दुष्टः प्रयोगः, दुष्टं वाक्यं पुरतः आगत्य सेत्स्यति। अतः तदिदं मा भूत्, समानकर्तृत्वमेव भवेत्। इषिकर्मणः अपि इषिणैककर्तृकात् धातोः अपि। एवं खलु? अतः तादृशसमानकर्तृकत्वे सत्येव तत्र सन् प्रत्ययः नान्यथा इति भावः। एवं खलु? ततः अग्रे कथयति वाग्रहणात् पक्षे वाक्यमपि एवं पिपठिषति, पठितुम् इच्छति नाम पिपठिषति इत्येव प्रयोगः कर्तव्यः अस्ति इति नास्ति। पक्षे वाक्यस्यापि प्रयोगः तत्र भवत्येव। एवं खलु? अतः पठितुम् इच्छति इति कस्यचित् धातोः क्लिष्टा जटिला क्रिया न ज्ञायते चेत् तुमुन्नन्तत्वात् इच्छति इति क्रियापदं च योजयित्वा वाक्यमपि वक्तुं शक्नुमः। पठितुम् इच्छति, गन्तुम् इच्छति, क्रीडितुम् इच्छति इत्यादीनि वाक्यानि अपि नितरां सम्भवन्ति। एवं खलु? अग्रे कथयति एवं पठधातोः विषये यावान् विशेषः आसीत् सः अत्र चर्चितः अभूत्। इदानीम् अग्रे किम् उच्यमानमस्ति तत् पश्यामः। कथयति
अथ अदभक्षणे इति धातुः, अदभक्षणे इति धातुः कस्मिन् गणे पठितः इति चेत् अदादिगणे पठितः। आदादिकः एषः धातुः। सनि घस्लुभावं स्मारयति। पूर्वं पठितमस्ति सूत्रं किं, लुङ् सनोर् घस्लु, एवं खलु। तत्र लुङि अपि सनि परतः अपि घस्लु इति लिदित्वं भजते, अतः घस् इत्येव अवशिष्यते। तत्र लुकारः यः वर्तते तस्य इतसंज्ञा भवति, एवं खलु। अतः घस् सन्, घस् स अग्रे कथयति। एकाच उपदेशे त्वतः व्याख्याता कथयति लुङ् सनोर्घस्लु इति घस् स इति स्थिते। स नाम सन्, केन सूत्रेण, धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यनेन सूत्रेण। घस् स इति स्थिते इटमाशङ्क्याः एकाच् इति एकाच उपदेशे इति नेट् एकाच उपदेशेऽनुदात्तात्, एवं खलु। उपदेशे यः धातुः एकाच अनुदात्तश्च ततः परतः विद्यमानस्य आर्धातुकस्य इडागमः न भवति, वा न वा। घस् स इति स्थिते आह, तत्र एतद् अवगतं खलु भवद्भिः। अद् इति धातुः अत्र उपदेशे वर्तते, सः च एकाच वर्तते, अनुदात्तश्च वर्तते, अतः ततः परतः विद्यमानस्य प्रकृते इडागमः न, ततः परतः विद्यमानस्य आर्धधातुकस्य सनः इडागमः न भवति इति भावः। प्रसिद्धः अयं विषयः अस्माभिः पूर्वं पठित एव अस्ति, एकाच उपदेशेऽनुदात्तात्। सम्यक्। ततः घस्य स इति स्थिते सस्य तत्त्वमिति मूले पश्यन्तु। सस्य तत्त्वं केन सूत्रेण, सस्यार्धधातुके इत्यनेन इति भावः। का स्थितिः जाता, घत् नाम सकारः, घस् घस्लादेशस्य यः सकारः तस्य तकारः, घत् स, एवं खलु। घत् घत् स, तदेव अग्रे कथयन्नस्ति, द्वित्वे अभ्यासजस्तुच्युत्वे इति भावः, एवं खलु। तर्हि तत्र घत् घत् स पूर्वभ्यासः हलादिशेषः, घ घत् स अभ्यासच्युत्वे सति घकारस्य जकारः आगच्छति, ज घत् स सन्यतः इत्यनेन अकारस्य इत्वम्, एवं खलु। जिघत् स जिघत्स इति, जिघत्स इति प्रकृते तत्र सन्नन्तः धातुः अस्माकं पुरतः लभ्यते। समीचीनम्। इदानीम् अस्य रूपाणि अस्माभिः वक्तव्यानि सन्ति। तत्र लटि क्षन्तव्यः, लटि जिघत्सति जिघत्सतः जिघत्सन्ति, जिघत्ससि जिघत्सथः जिघत्सथ, जिघत्सामि जिघत्सावः जिघत्सामः। अर्थः कः, अत्तुमिच्छति जिघत्सति इति उक्तं खलु। अत्तुम् अर्थात् भक्षयितुं, खादितुम् इति वा अर्थः, एवं खलु। तत्र जिघत्सति जिघत्सतः जिघत्सन्ति, जिघत्ससि जिघत्सथः जिघत्सथ, जिघत्सामि जिघत्साव जिघत्सावः जिघत्सामः। लिटि आमः क्रीडिटि, जिघत्साञ्चकार जिघत्साञ्चक्रथुः जिघत्साञ्चक्रुः, जिघत्साञ्चक्रथुः नैव जिघत्साञ्चकर्थ जिघत्साञ्चक्रथुः
जिघत्सान् चक्रुः, जिघत्सान् चक्रे, जिघत्सान् चक्रुवहे, जिघत्सान् चक्रिमहे। एवं खलु भुविलिटि आमन्तात् भुविलिटि जिघत्सां बभूव, जिघत्सां बभूवतुः, जिघत्सां बभूवुः, जिघत्सां बभूविथ, जिघत्सां बभूवथुः, जिघत्सां बभूव, जिघत्सां बभूव, जिघत्सां बभूविव, जिघत्सां बभूविम। असिलिटि जिघत्सामास, जिघत्सामासतुः, जिघत्सामासुः, जिघत्सामासिथ, जिघत्सामासतुः, जिघत्सामास, जिघत्सामास, जिघत्सामासिव, जिघत्सामासिम इति लिटि। ततः लुटि जिघित्सिता, जिघित्सितारौ, जिघित्सितारः, जिघित्सितासि, जिघित्सितास्थः, जिघित्सितास्था, जिघित्सितास्मि, जिघित्सितास्वः, जिघित्सितास्मः। लुटि जिघित्सिष्यति, जिघित्सिष्यतः, जिघित्सिष्यन्ति, जिघित्सिष्यसि, जिघित्सिष्यथः, जिघित्सिष्यथ, जिघित्सिष्यामि, जिघित्सिष्यावः, जिघित्सिष्यामः। ततः लोटि जिघत्सतु, जिघत्सतां, जिघत्सन्तु, जिघत्सत्थः, जिघत्सथां, जिघत्सथ, जिघत्सानि, जिघत्साव, जिघत्साम। आत्मनेपदपक्षे नैव क्षन्तव्यः, लुटि उक्तानि खलु, इदानीं लङि अजिघत्सत्, अजिघत्सताम्, अजिघत्सन्, अजिघत्सः, अजिघत्सतम्, अजिघत्सत, अजिघत्सम्, अजिघत्साव, अजिघत्साम। विधिलिङि जिघत्सेत्, जिघत्सेतां, जिघत्सेयुः, जिघत्सेः, जिघत्सेतं, जिघत्सेत, जिघत्सेयं, जिघत्सेव, जिघत्सेम। आशीलिङि जिघत्स्यात्, जिघत्स्यास्तां, जिघत्स्यासुः, जिघत्स्याः, जिघत्स्यास्तं, जिघत्स्यास्त, जिघत्स्यासं, जिघत्स्यास्व, जिघत्स्यास्म। ततः लुङि अजिजिघत्सत्, अजिजिघत्सताम्, अजिजिघत्सन्, अजिजिघत्सः, अजिजिघत्सतम्, अजिजिघत्सत, अजिजिघत्सम्, अजिजिघत्साव, अजिजिघत्साम। लृङ्लकारे अजिघत्सिष्यत्, अजिघत्सिष्यत्, अजिघत्सिष्यताम्, अजिघत्सिष्यथ, किं पुनः वदामि लृङ्लकारे अजिघत्सिष्यत्, अजिघत्सिष्यताम्, अजिघत्सिष्यन्, अजिघत्सिष्यः, अजिघत्सिष्यताम्, शिष्यतम्, अजिघत्सिष्यत, अजिघत्सिष्यम्, अजिघत्सिष्याव, अजिघत्सिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति ईर्ष्यधातोः विषये कथयति। तत्रादौ अस्माभिः ण्यन्तप्रकरणे ईर्ष्यते तृतीयस्य इति वाच्यम् इति यद्वार्तिकं पठितं तस्य वार्तिकस्य अत्र उदाहरणं दीयमानमस्ति। कथयति ईर्ष्यते तृतीयस्य इति ईसनोर्द्वित्वं। व्याख्याता कथयति तृतीयस्य व्यञ्जनस्य इति पक्षे ईर्ष्य इत्यत्र ईर्ष्य इस् इत्यत्र ईर्ष्यधातुः भवति खलु, सन् इति प्रत्ययः भवति, तस्य इडागमः भवति। कथयति ईर्ष्य इत्यत्र यकारमात्रस्य द्वित्वे खलु यकारः, तर्हि का स्थितिः जायते? ईर्ष्य ईर्ष् यि सति द्वित्वे सनः षत्वे संयुक्तद्वियकारं रूपमिति भावः। एवं खलु, तत्र ईर्ष्यि ईषति तदाह ईर्ष्यि षतीति। वस्तुतः संयुक्तद्वियकारं रूपं तु बालमनोरमासम्मतं। तत्र सम्पादकः कथयति, पश्यन्तु, तृतीयव्यञ्जनमात्रस्य द्वित्वमिति बालमनोरमामतेन। तत्र मूले तु ईर्ष्यि ईषति नाम
तृतीययकारसहितः यः एकाच् समुदायः इ इति तस्य द्वित्वं दृश्यते मूले तु एवमेव खलु। अतः मूले तु ईर्ष्यि ईषति इति प्रयोगः अस्ति दृश्यमानः। ईर्ष्यि ईषति एवं खलु। तर्हि अस्तु, एकवारं व्याख्यातारं पठित्वा आगच्छामः, तस्य का दृष्टिः इति कथयति। तथा च सन्नन्ते ईकार रेफ षकार यकार द्वित्वेकारषकाराः। ईकारः भवति, रेफः भवति, षकारः भवति, यकारः भवति, द्वित्व इकारषकाराः। एषः प्रक्रियाक्रमः इति न उच्यमानः अस्ति। अग्रे कथयति तृतीयस्यैकाचः इति पक्षे ईर्ष्य ईस इति स्थिते स इत्यस्य द्वित्वे अभ्यासस्य इत्वे सकारद्वयस्यापि रूपमाः ईर्ष्यि शिषति। मूले अस्ति खलु ईर्ष्यि शिषति। कथयति अत्र तु सन्नन्ते ईकार रेफ षकार यकारेकारषकारे कारषकाराकाराः। नाम आदौ ईकारः भवति, तदनन्तरं रेफः भवति, ईकार रेफ षकारः भवति। मूलेपि पश्यन्तः गच्छन्तु, तत्र तथैव अस्ति खलु। षकारः भवति, तदनन्तरं यकारः भवति, तदनन्तरं यकार इकारः भवति, तदनन्तरं षकारः भवति, तदनन्तरं पुनः इकारः भवति, तदनन्तरं पुनः षकारः भवति, तदनन्तरं पुनः अकारः भवति। नाम सन्नन्ते एतावान् विषयमस्ति। पूर्वं तु एतेन किमुक्तं, प्रथमपक्षे ईकारः भवति, तदनन्तरं रेफः भवति। ईकारः नाम धातोः ईकारः इ इति, तदनन्तरं र भवति, तदनन्तरं षकारः भवति, तदनन्तरं यकारः भवति, यकारद्वित्वं भवति, नाम यकारद्वयं भवति, ततः इकारः भवति, तदनन्तरं षकारः भवति। प्रथमे पक्षे किञ्चित् भेदः दृश्यते मूलकारापेक्षया बालमनोर्माकारस्य। सम्यक् इति अस्ति। अतः एवं रूपद्वयं भवति। वयं तु मूलमादाय एव रूपाणि वदामः। तत्र किमुक्तम् आदौ ईर्ष्यि ईषति इति, एवं खलु। तर्हि ईर्ष्यि ईषति, ईर्ष्यि ईषतः, ईर्ष्यि ईषन्ति, एवं खलु। मध्यमपुरुषे ईर्ष्यि ईषसि, ईर्ष्यि ईषथः, ईर्ष्यि ईषथ, ईर्ष्यि ईषामि, ईर्ष्यि ईषावः, ईर्ष्यि ईषामः। सम्यक्। ततः तत्र लिटि आमन्तात् क्रियः अनुप्रयोगे ईर्ष्यि ईशान् चकार, ईर्ष्यि ईशान् चक्रतुः, ईर्ष्यि ईशान् चक्रुः, ईर्ष्यि ईशान् चकर्थ, ईर्ष्यि ईशान् चक्रथुः, ईर्ष्यि ईशान् चक्र, ईर्ष्यि ईशान् चक्र, नैव ईर्ष्यि ईशान् चकार, ईर्ष्यि ईशान् चकर, ईर्ष्यि ईशान् चकृव, ईर्ष्यि ईशान् चकृम, एवं खलु। भुविलिटि तत्र ईर्ष्यि ईशां बभूव, ईर्ष्यि ईशां बभूवतुः, ईर्ष्यि ईशां बभूवुः, ईर्ष्यि ईशां बभूविथ, ईर्ष्यि ईशां बभूवथुः, ईर्ष्यि ईशां बभूव, ईर्ष्यि ईशां बभूव, ईर्ष्यि ईशां बभूविव, ईर्ष्यि ईशां बभूविम। आमन्तात् असिलिटि ईर्ष्यि ईशामास, ईर्ष्यि ईशामासतुः, ईर्ष्यि ईशामासुः, ईर्ष्यि ईशामासिथ, ईर्ष्यि ईशामासथुः, ईर्ष्यि ईशामास, ईर्ष्यि ईशामास, ईर्ष्यि ईशामासिव, ईर्ष्यि ईशामासिम इति लिटिरूपाणि भवन्ति। तत्र लुटि ईर्ष्यि ईशिता, ईर्ष्यि ईशितारौ, ईर्ष्यि ईशितारः, ईर्ष्यि ईशितासि, ईर्ष्यि ईशितास्थः, ईर्ष्यि ईशितास्थ, ईर्ष्यि ईशितास्मि, ईर्ष्यि ईशितास्वः, ईर्ष्यि ईशितास्मः। लृटि ईर्ष्यि ईशिता,
एवम् ईर्षि ईशिष्यति ईर्षि ईशिष्यतः ईर्षि ईशिष्यत् ईर्षि ईर्षि ईशिष्यन्ति एवं खलु ईर्षि ईशिष्यसि ईर्षि ईशिष्यथः ईर्षि ईशिष्यत्थ ईर्षि ईशिष्यामि ईर्षि ईशिष्यावः ईर्षि ईशिष्यामः अग्रे लोट् भवति तत्र ईर्षि ईशतु ईर्षि ईशतात् ईर्षि ईशताम् ईर्षि ईशन्तु ईर्षि ईशथाः क्षन्तव्य ईर्षि ईशा नैव ईर्षि एवमेव ईर्षि ईश ईर्षि ईशतात् ईर्षि ईशतम् ईर्षि ईशता उत्तमपुरुषे ईर्षि ईशाणि ईर्षि ईशाव ईर्षि ईशाम एवं खलु अत्र किञ्चित् उच्चारणे किञ्चित् व्यायामः अपेक्षितः लङि तु आडजादीनाम् आटश्च एतत् स्मर्तव्यम् अतः ऐर्षि ईषत् ऐर्षि ईषताम् ऐर्षि ईशन् ऐर्षि ईशः ऐर्षि ईशतम् ऐर्षि ईशता ऐर्षि ईशम् ऐर्षि ईशाव ऐर्षि ईशाम ततः विधिलिङ्गकारः भवति ईर्षि ईशयत् ईर्षि ईशयताम् नैव एवं सम्यक् ईर्षि ईशेयुः ईर्षि ईशेः ईर्षि ईशयतम् ईर्षि ईशयता ईर्षि ईशेयम् ईर्षि ईशेव ईर्षि ईशेम आशीलिङ्गे ईर्षि ईष्यात् ईर्षि ईष्यास्ताम् ईर्षि ईष्यासुः ईर्षि ईष्याः ईर्षि ईष्यास्तम् ईर्षि ईष्यास्ता ईर्षि ईष्यासम् ईर्षि ईष्यास्व ईर्षि ईष्यास्म समीचीनं लुङि ऐर्षि ईषीत् ऐर्षि ईशी ऐर्षि ईशिष्टाम् ऐर्षि ईशिषुः ऐर्षि ईशिषुः एवं खलु नैव तत्र किमुक्तम् ऐर्षि ईषीत् ऐर्षि ईशताम् ऐर्षि ईशन् ऐर्षि एवम् ऐर्षि ईशीः ऐर्षि ईशिष्टम् ऐर्षि ईशिष्टा ऐर्षि ईशिष्म ऐर्षि ईशिषम् ऐर्षि ईशिषाव ऐर्षि ईशिषाम एवं खलु लृ तत्र रूपाणि भवेयुः ऐर्षि शिष्यत् ऐर्षि शिष्यताम् ऐर्षि शिष्यन् ऐर्षि शिष्यः ऐर्षि शिष्यतम् ऐर्षि शिष्यता ऐर्षि शिष्यम् ऐर्षि शिष्याव ऐर्षि शिष्याम एवं खलु ततः तृतीयस्य नाम ईर्षते तृतीयस्येति वाच्यं नाम तृतीयस्य एकाचः इति यदि उच्यते तर्हि समः स इत्येतस्य द्वित्वे सति मूले रूपं दत्तमस्ति ईर्षि शिषति अत्र कथं रूपाणि भवेयुः तर्हि भेदः अस्ति खलु पूर्वापेक्षा अधुनापेक्षा पूर्वं तु ईर्षि ईषति इति जातम् इदानीम् ईर्षि शिषति इति अस्ति अतः ईर्षि शिषति ईर्षि शिषतः ईर्षि शिषन्ति ईर्षि शिषसि ईर्षि शिषथः ईर्षि शिषथ ईर्षि शिषामि ईर्षि शिषावः ईर्षि शिषामः इति लटिरूपाणि अत्र लिट आरभ्य यानि रूपाणि भवन्ति तानि रूपाणि वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन् तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च तिङन्ते सन्प्रकरणस्यास्य अथवा सन्नन्तप्रकरणस्यास्य अस्माकं क्रमे प्रथमः एषः पाठः सम्पन्नः भवति अग्रिमे पाठे
ईर्ष्यधातोः रूपाणि आदौ उक्त्वा ततः अग्रिमे विचारेषु प्रविशामः। तावता नमः सर्वेभ्यः श्रोतृभ्यः।